विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन् आत्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। परम आदरणीयः अस्य कार्यक्रमस्य अध्यक्षः श्रीमन्त केशवराज पंथी महाशयः, मुख्यातिथयः नेपाल सर्वकारस्य मन्त्रिणः माननीय श्रीमन्त शक्तिबहादुर बस्नेत महाशयः, विशिष्टातिथयः नेपाल संस्कृत विश्वविद्यालयस्य उपकुलपति श्रीमन्त यादव प्रकाश लामिछाने महाशयः, प्रमुख वक्तारः श्रीमन्तः आचार्यः केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतयः श्रीनिवास वरखेडी महाशयः, विशिष्टा अतिथयः आचार्य शशिकुमार महाशयः, शशिप्रभा कुमार महाशयः, पुनश्च विशिष्टा अतिथयः श्रीमन्तः दिनेश कामत महाशयः, संस्कृत भारत्याः विशिष्ट व्यक्तित्वभूताः, पुनश्च अत्र कार्यक्रमे समुपस्थिताः विभिन्नेभ्यः विश्वविद्यालयेभ्यः समागताः कुलपतयः कुलाधिपतयः अपि अत्र विराजन्ते, पुनश्च आचार्याः निर्देशकाः, अत्र नेपालात् समागताः विभिन्नेभ्यः क्षेत्रेभ्यः विद्वांसः विदुष्यः विद्यार्थिनः अन्ये नागरिकाश्च सभ्या नागरिकाश्च, अहम् अत्यन्तं प्रसीदामि अद्य भवतां भवतीनां च अत्र दर्शनेन। साक्षात् नेपालभूमि तीर्थभूता सञ्जाता तीर्थी कुर्वन्ति साधव इति सर्वत्र समुद्घुष्टमेव भवन्तः साधवः समागत्य अत्र पवित्रयन्ति इति महत् गौरवास्पदम् अस्माकं कृते। भारत नेपालौ वस्तुतः अद्यतन राजनीतिक सीमाङ्कनात् पूर्वस्मादेव संस्कृतभाषायाः प्रयोगपूर्वकं संस्कृते सन्निहित ज्ञानभाण्डागाराणां संयुक्त सम्पत्तिरूपेण सहजतया आदानप्रदाने अकुरुताम्। एतस्य माहात्म्यम् अद्य ततोपि अधिकं प्रतिभाति। अद्यतने नेपालस्य शिक्षा प्रणाली भारतात् न भिन्ना इति सर्वप्रसिद्धमेव। अतएव नेपाल भारत विशिष्ट विद्वज्जनानां परस्पर संवादात् संसारस्य कल्याणाय महत्वपूर्णा भूमिका निर्धारिता भविष्यति इति मे विश्वासः। कथञ्च भविष्यं निर्धारणीयं संसारस्य कल्याणञ्च कथं स्यादिति संस्कृतज्ञैः विद्वज्जनैः एव सर्वकाराणां कृते अपि मार्गः प्रदर्शनीय एव। अन्यथा सर्वकाराः कथं जानीयुः अस्माभिः किं कर्तव्यमिति। यदि विद्वांसः मार्गं प्रदर्शयन्ति तदैव सर्वकाराः अपि कार्यं कर्तुं समर्थाः भवन्ति। अद्यत्वे वैश्विकसन्दर्भेषु संस्कृतवाङ्मयम् अस्मान् कीदृशं दिङ्निर्देशनं करोति इति स्पष्टतया अस्माभिः प्रदर्शनीयमेव। नेपाल भारत विद्वज्जनानां समानचिन्तनप्रणाल्या निश्चयेन समग्रस्य अपि विश्वस्य नेतृत्वं द्वयोर्देशयोः संस्कृतजनैरेव ग्रहीतव्यमिति सम्मेलनम् इदं निर्धारयिष्यति इति मम विश्वासः। संस्कृते या ज्ञानपरम्परा अस्ति सैव भारत ज्ञानपरम्परा, भारतीय ज्ञानपरम्परा, नेपाल ज्ञानपरम्परा समानरूपतया अस्माभिः वक्तुं शक्यते। सा परम्परा अविच्छिन्नतया अद्यावधि विराजते। तस्याः परम्परायाः इदानीं किञ्चित् भारतवर्षे अथवा विशेषतः भारते अध्ययनं प्रारभते। नेपाले अपि तस्य प्रभावः भविष्यति एव शीघ्रतया। अतएव तस्याः या ज्ञानपरम्परा अस्ति तस्याः परम्परायाः अस्माभिः पुनरपि उज्जीवनं करणीयम् इति अहं निवेदयामि। प्राचीन भारतवर्षे संस्कृतं लोकभाषा जनभाषा आसीत्। अत्र उदाहरणत्वेन वाल्मीकिरामायणं वयं द्रष्टुं शक्नुमः। यदि वाचं वदिष्यामि द्विजातिरिव संस्कृतां रावणं मन्यमाना मां सीता भीता भविष्यति। हनुमान वदति यदि अहं
भगवत्या सीतया सह संस्कृतेन वदिष्यामि तर्हि कदाचित् रावणः संस्कृतं वदति। अस्य तात्पर्यं रावणः सीतया सह सर्वदा यदापि संवादाय गच्छति स्म तस्मिन् काले स संस्कृतम् अवोचत्। अतएव स हनुमान् चिन्तयति यदि संस्कृतं वदामि तर्हि कदाचित् सीता रावण अयमिति मन्यमाना भीता भविष्यति। अस्य तात्पर्यं किम्? सीता जगज्जननी मनुष्यरूपेण वर्तते, सा संस्कृतं वदति। रावणः राक्षसः संस्कृतं वदति। हनुमान् वानरजातीयः संस्कृतं वदति। पुनश्च यदा हनुमता सह भगवतो रामस्य मेलनम् अभूत् तस्मिन् काले हनुमता सह भगवान् राम संस्कृतेन अवादीत्। अतएव भगवान् राम वदति, वाल्मीक्यामेव अस्ति, बहु व्याहरतानेन न किंचित् अपभाषितं नूनं व्याकरणं कृष्णम् अनेन बहुधा श्रुतम्। हनुमान् सम्यक् संस्कृतं वदति, व्याकरणगता त्रुटि कुत्रापि नास्ति इति भगवान् राम वदति। अस्य तात्पर्यं राजा रामः संस्कृतं वदति। सर्वे अपि मनुष्याः पशवः, न केवलं मनुष्याः पशवः राक्षसाः सर्वे संस्कृतं वदन्ति स्म इत्यस्य तात्पर्यमस्ति अद्यापि संस्कृतं लोकभाषा, राष्ट्रभाषा, देवभाषा नास्ति। देवभाषा तु अस्ति एव, सर्वे वक्तुं शक्ष्यन्ति एव। अतएव अस्माभिः अयमपि प्रयासः पुनरपि कर्तव्यम्। अत्र संस्कृतभारत्याः महनीयाः विद्वांसः सन्ति, ते तस्मिन्नेव कर्मणि संलग्नाः सन्ति, अहं जानामि। अनेन सम्मेलनेन अनेके विषयाः निर्धारणीयाः भविष्यन्ति अहं चिन्तयामि। यथा अस्माकं पूर्वजैः ये ग्रन्थाः लिखिताः तेषां ग्रन्थानाम् अप्रकाशितानां ग्रन्थानां संख्या कियती अस्ति इति वयं न वक्तुं शक्नुमः अद्यापि। अहं तु चिन्तयामि नेपाले प्राय 20 लक्षात्मकाः हस्तलिखितग्रन्थाः अप्रकाशिताः सन्ति। तेषु ग्रन्थेषु किम् अस्ति अद्यापि वयं न जानीमः। पुनश्च चीनदेशे प्राय 50 लक्षात्मकाः हस्तलिखितग्रन्थाः सन्ति। अहं स्वयमेव दृष्टवान्। तेषु ग्रन्थेषु किम् अस्ति वयम् अद्यापि न जानीमः। पुनश्च भारते अपि तथैव सन्ति। सर्वम् आधृत्य अहं तु चिन्तयामि 1 कोटि संस्कृत हस्तलिखितग्रन्थाः सन्ति। येषां ग्रन्थानां सम्पादनं संस्करणम् अद्यापि नास्ति। एतद् अस्माभिः करणीयमेव अस्ति। अत्र अहं निवेदयामि संस्कृतविश्वविद्यालयैः एतत् कर्म करणीयमेव अस्ति। अहं चिन्तयामि अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतयः ते प्रयत्नरताः सन्ति। भविष्ये एकं केन्द्रं भवतु नेपालभारतयोर्मध्ये, उभयत्र विद्वांसः उपविश्य तस्य कर्मसु संलग्ना भवेयुः। किञ्चित् गतवर्षे अहं भारतप्रधानमन्त्रिणा मोदिना महनीयैः मोदिभिः सह मिलितवान्। तस्मिन् काले I was there in India. I requested to Prime Minister of India about the manuscript which are not published still. एतेषां ग्रन्थानां सम्पादनाय प्रकाशनाय अत्यन्तम् उत्सुकः अस्ति। तदानीं स अवोचत्, अहं सन्नद्धः अस्मि, यदि कोऽपि करोति, कः करोति भवान् वदतु, अहं तान् वदिष्यामि, कियत् द्रव्यम् आवश्यकं तदपि अहं दास्यामि इति प्रधानमन्त्रिणा तदानीम् अवोचन्। इदानीम् अहं चिन्तयामि ते दास्यन्ति एव, परन्तु विश्वविद्यालये एव कर्तव्यं, ते तु न स्वयं कर्तुं शक्नुवन्ति। चीनदेशे ये हस्तलिखितग्रन्थाः सन्ति तेषां तु कैटलॉग अपि नास्ति, एतावत् सूची अपि नास्ति। अतएव तेषां ग्रन्थानामपि सर्वे संस्कृतग्रन्थाः उभयत्र चीनदेशे स्थापिताः सन्ति। एकं पुस्तकं मया अपि तत् आनीय सम्पादितम् अस्ति। अतएव एकं तादृशं केन्द्रं हस्तलिखितग्रन्थानां कृते स्यात् यत्र वयम् उपविश्य कार्यं कर्तुं शक्नुमः। पुनश्च पश्यन्तु, अनेके वैदेशिकाः भारतम् आगत्य संस्कृतम् अध्येतुम् इच्छन्ति, अनेके आगच्छन्ति अपि, परन्तु एवं विधं किमपि स्थानम् अद्यापि नास्ति यत्र आगत्य सम्यक्तया उपविश्य पठितुं शक्नुयुः। यथा ह्वेन्साङ्ग महोदयः 5मे शतके भारतम् आगत्य 18 वर्षाणि नालन्दायां स्थित्वा संस्कृतशास्त्राणि अधीतवान्। तदनन्तरं चीनदेशं गत्वा सर्वेषां संस्कृतग्रन्थानां प्रकाशनं सम्पादनम् अकरोत् तस्मिन् काले। तथैव अस्माभिः इदानीमपि तादृशं विशिष्टं केन्द्रम् एकं संस्थापनीयं यत्र वैदेशिका आगत्य सम्यक्तया संस्कृतम् अध्येतुं, यद्यपि सन्ति अनेकानि संस्थानानि वयं जानीमः, परन्तु तानि पर्याप्तानि न सन्ति। अत्र अहं बरखेडी महोदयान् पूर्वमपि निवेदितवान्, ते इदानीं कुर्वन्तः सन्ति इति गौरवास्पदम्। इतः परं ते इतोपि अधिकं करिष्यन्ति इति अहं जानामि। तेषां यत्
कर्तृत्व क्षमता वर्तते तत् अभूतपूर्वम् अस्ति। पुनश्च वयं ब्रूम एतद्देश प्रसूतस्य सकाशात् अग्रजन्मनः स्वंसं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानव इत्यत्र अग्रजन्मा नाम इदानीं क संस्कृत विद्वांस एव अग्रजन्मानः। यदि ते प्रयासं करिष्यन्ति आ संसारं जनाः संस्कृतज्ञा भविष्यन्ति, ते आचरणमपि ज्ञास्यन्ति। अतएव अस्माभिः भारतवर्षीय ज्ञानपरम्पराया कृते आचार्य इदानीम् अधिकं किमपि चिन्तनीयम्, अधिकं कर्म करणीयम् इति अहं निवेदयामि। पुनश्च योगविज्ञानम् अस्माभिः ज्ञायते। इदानीं पश्यन्तु, अनेके जना योगं कुर्वन्ति, वयं प्रायः सर्वे अपि योगे संलग्नाः इदानीं परन्तु योगे किम् अस्ति? 8 अङ्गाः, तत्र केवलम् अङ्गद्वयमेव इदानीम् अस्माभिः अभ्यस्यते। आसनानाम् अभ्यासः किञ्चित्, प्राणायाम यद्यपि नास्ति स तु प्राणव्यायाम एव। प्राणव्यायाम पुनश्च आसनानाम् अस्माभिः अभ्यासः क्रियते। अन्ये 6 अङ्गानां विषये अस्माकं चिन्तनं नास्ति। तादृशं स्थानम् आवश्यकं यत्र समाधीनां विषये शिक्षणं स्यात्, जनाः समाधिं प्रविशेयुः। तथाविधमपि अस्माभिः किमपि चिन्तनीयम्, अन्यथा वयं केवलम् आसने एव रमामहे इति न साधु। अद्यापि भारतवर्षे एवंविधा योगिनः सन्ति ये एतत् सर्वं कुर्वन्ति। तदर्थमपि एकं केन्द्रं स्यात्। पश्यन्तु, महाभारते यदा द्रोणाचार्यः शरीरं त्यक्तुं समुद्यतः, तस्य पार्श्वे योग आसीत्, योगविज्ञानम् आसीत्। कथं शरीरं त्यक्तव्यम् इति तेन सद्य एव रथात् अवतीर्य प्राणायामेन शरीरं त्यक्तं। पुनश्च भीष्मपितामहेनापि तथैव कृतं। तादृशं विज्ञानम् अस्माकं पार्श्वे अस्ति, परन्तु अद्य तु किमपि न दृश्यते। अतएव एतद् विज्ञानमपि अस्माभिः शिक्षणीयम्, अन्वेष्टव्यम्, एवंविधा जनाः अन्वेष्टव्या, एवंविधं केन्द्रं च स्यात् इति अहं निवेदयामि। तत्र कदाचित् मृत्युविज्ञानमपि, पुनश्च व्यावहारिकसंस्कृतशिक्षणाय अपि नेपाले एकं केन्द्रं स्यात्। इदानीम् अहं निवेदयामि, संस्कृतभारत्या महाशयाः विद्वांसः अत्र सन्ति। अनेके अत्र संस्कृतभारतीतः अधीत्य समागताः विद्वांसः सन्ति। भारते तु सन्ति एव, विश्वे सन्ति। यत्र कुत्रापि अहं गच्छामि तत्र पश्यामि संस्कृतभारत्या अहं पठितवान् इति, पठितवती वा जनाः वदन्ति। अत्रापि एकं विशिष्टं केन्द्रं स्यात् यत्र जनाः आगत्य निस्सङ्कतया संस्कृतं पठेयुः। अतएव एवंविधा अनेके विषयाः सन्ति। मम कालः न्यूनः अस्ति। भवतां सर्वेषां भवतीनां च सर्वासां पुनः अपि स्वागतं व्याहृत्य अत्र आगतवन्तः काष्ठमण्डपे। अत्रैव समीपे एव एके योगिनः आसन्। अस्मिन्नेव क्षेत्रे ते 50-100 वर्षाणि जीवितवन्तः। किञ्चित् वर्षपूर्वं 5 वर्षपूर्वं ते शरीरं त्यक्तवन्तः। ते महान्त भारतात् कश्मीरात् ते आगता। अत्रैव तेषां स्थानम् अस्ति। यदि समय भविष्यति वयमपि गमिष्यामः। अत्र अन्येपि अनेके योगिनः नेपाले इदानीमपि सन्ति। तेषां विषये, तासां विषये, योगिनीनां विषये च वार्तां करिष्यामः इत्येव उक्त्वा भवतां सर्वेषां पुनरपि स्वागतं। धन्यवादं वितीर्य अहं विरमामि। धन्यवादः।